जय श्री श्री राम, राम रक्षा स्तोत्र श्लोक वीस एकवीस आणि बावीस या श्लोकांमध्ये मानवाचे रक्षण करणारे कवच मागितले आहे पिढांपासून सर्व व्याधींपासून तसेच अमानवीय शक्तीपासून मनुष्याचे रक्षण करणारे कवच हे या तीन श्लोकांमध्ये मागितले आहे आज धनुषा विषुस्पृशा वक्षया शुगनिस्सङ्गः सङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रगूतमः आत्तसज्जधनुषा विशुस्पृशा वक्षया शुगनिसङ्गः रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरोबली काकुत्स्थः पुरुषः पूर्णः कौशल्येयो रघूतमः आत्तसज्ज धनुषा विशुस्पृशा वक्षया शु गनिस्सङ्गः सङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्ध कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौशल्येयो रघूत्तमः आत्तसज्ज धनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः सङ्गिनौ रक्षणाय मम लक्ष्मणा वग्रतः पथि सदैव गच्छता। सन्नद्ध कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माक रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौशल्येयो रगूतमः आत्मसज्जधनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्ध कवची खड्गी धरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौशल्येयो रघूत्तमः आत्मसज्ज धनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः सङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छता। सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रगूतमः आत्तसज्जधनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः सङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघूतमः आत्तसज्जधनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः सङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्ध कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघूत्तमः आत्तसज्ज धनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छता सन्नद्ध कवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माक रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रगौतमः आत्तसज्जधनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः रक्षणाय मम रामलक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्ध कवची खड्गी धरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौशल्ये यो रघूत्तमः आत्मसज्ज धनुषा विशुस्पृशा वक्षया शुगनिस्सङ्गः सङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्धकवची खड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरोबली काकुत्स्थः पुरुषः पूर्णः कौशल्येयो रघूत्तमः जय श्रीराम